हरि ओम। देहि सौभाग्यमारोग्यम देहि मे परमं सुखम रूपम देहि जयं देहि यशो देहि दुषो जहि। उपस्थिताः समेपि श्रोतारः अद्याहं पुनः वाक्यपदीयस्य ब्रह्मकाण्डं पाठयितुं भवतां पुरतः उपस्थितोऽस्मि। एतावत् पर्यन्तम् अयं विषयः आसीत् यद् शब्दे शक्तिद्वयं ग्राहकत्वम् अथ च ग्राह्यत्वम्। इदानीम् अपरः एकः प्रसङ्गः आगच्छति यद् संज्ञासंगिभावः एकत्र न भवति। संज्ञासंगिभावः भेदे एव संभवति। यदि संज्ञाभावः भेदे एव संभवति चेत् एकस्मिन्नेव शब्दे संज्ञासंगिभावयोः उपपत्तिः कथं? विरोधात्। यतोहि संज्ञा भिन्ना भवति, संगी च भिन्नं भवति, संगिनं च भिन्नं भवति, या संगी भिन्नः भवति इति। एवं रीत्या संज्ञासंगिनोः एकस्मिन् गणे विरोधात् एकस्मिन् शब्दे संगित्वं संज्ञात्वं च न संभवति इति मनसि निधाय इदं पद्यं लिखति आचार्यः यद् भेदेन अवगृहीतौ द्वौ शब्दधर्मावपोद्धृतौ भेद कार्येषु हेतुत्वम् अविरोधेन गच्छतः। शब्दधर्मौ अपोद्धृतौ भेदेन द्वौ अवगृहीतौ भेद कार्येषु अविरोधेन हेतुत्वं गच्छतः इति पद्यस्य अन्वयः। तत्र शब्दधर्मौ इत्यस्य अर्थात् शब्दस्य धर्मिणी शब्दरूपे धर्मिणी वा वाच्यत्वं वाचकत्वमिति द्वौ धर्मौ उपलभ्येते। एकस्मिन् धर्मिणि शब्दरूपे धर्मिणि वाच्यत्वं वाचकत्वं च द्वौ धर्मौ उपलभ्येते इति शब्दधर्मौ। अपोद्धृतौ शब्दस्वरूपतयः वस्तुतः अभिन्नावपि शब्दस्वरूपतया वस्तुतः अभिन्नावपि बुद्धिभेदेन पृथक् कल्पितौ वर्तेते वाच्यवाचक विभागेन द्वौ विविक्तौ अथ च अवगृहीतौ ज्ञातौ स्तः। भेद कार्येषु अर्थात संज्ञा संगी रूप भेद कार्येषु संज्ञा संगी भेद निमित्तकः ढग्यादि प्रत्यय विधुषु च अविरोधेन अभेदेपि विरोधाभावेन अभेदेपि भेद बुद्ध्या हेतुत्वं निमित्तत्वं गच्छतः इति गच्छतः प्राप्तः या प्राप्तौ भवतः इति पद्ये समागतानि यानि पदानि सन्ति तेषां पदजन्यानां तेषां पदानाम् अयमर्थः। अनेन पद्यमाध्यमेन वा वस्तुतः भर्तृहरिः किं वक्तुमिच्छति, किं भणितुमिच्छति इति मुख्यतः अयमेव विचारणीयः विषयः वर्तते। तत्र लोके
शास्त्रे च संज्ञासंगिभावः भिन्नयोः एव दृश्यते। लोकेपि उदाहरणेन अहं कथयिष्यामि। लोके अथ च शास्त्रे उभयोः संज्ञासंगिभावः भिन्नयोः एव दृश्यते। एकस्मिन् संज्ञासंगिभावः न लोके दृश्यते न वा शास्त्रे दृश्यते। लोके यथा देवदत्तः इति वर्तते, तो व्यक्ति विशेषे मासपिंड विशेषे वा संकेतितः देवदत्तादि शब्दः संज्ञावाचकः भवति। तस्माद् अन्यः शब्दात् अन्यः यः पिंड विशेषः बोध्यः भवति सः संगी। अमुं विषयम् इत्थमपि ज्ञातव्यम्, इत्थमपि ज्ञातुं शक्नुमः यद् शब्दस्य श्रवणं शब्दः श्रवणेन्द्रियजन्य ज्ञान विषयः भवति। अर्थः चक्षुरेन्द्रियजन्य ज्ञान विषयः भवति। अतः शब्दार्थयोः भिन्नेन्द्रियग्राह्यत्वात् भेदः वर्तते, अभेदः न भवितुं शक्नोति। यतः शब्दः श्रवणेन्द्रियजन्य ज्ञान विषयः संज्ञावाचकः, तस्मात् श्रवणेन्द्रियजन्य ज्ञान विषयाद् अन्यः यः शब्दः अन्यः यः मास पिंड विशेषः अर्थरूपः बोध्यः भवति, तस्य प्रत्यक्षात्मकं ज्ञानं चक्षुरेन्द्रियेण भवति। एवं सति इदमेव सिद्ध्यति यद् संज्ञासंगिभावः भिन्नयोः एव दृश्यते। भिन्नयोरे संज्ञासंगिभावः एके न भवति, भेदे एव संज्ञासंगिभावः। शास्त्रेपि यथा वृद्धिरादैच्यिति सूत्रम् गुणवृद्ध्यादि शब्दः संकेतितः संज्ञा भवति। गुणशब्दः आदेङ्गुणः इति सूत्रेण संकेतितः गुणशब्दः संज्ञाबोधकः। एवमेव वृद्धिरादैच्य इति सूत्रेण संकेतितः यः वृद्धिशब्दः सः वृद्धिशब्दः संज्ञावाचकः। किन्तु तस्मादन्यः गुणशब्दाद् अन्यः यः अदेङ्ग वर्तते आदैच्य वर्तते सः बोध्यः संगी इति। अर्थात गुणपद बोध्यः आदेङ्ग, वृद्धिपद बोध्यः आदैच्य इति। एवं रीत्या शास्त्रेपि संज्ञासंगिनोर्भावः भेदे एव दृश्यते। एवं रीत्या यथा संज्ञासंगिभावः लोके भिन्नयोरेव दृश्यते, भेदे एव दृश्यते, तथा शास्त्रेपि संज्ञासंगिभावः भेदे एव दृश्यते। एवंच यदि सर्वत्र लोकवेदयोः लोके वेदे च संज्ञासंगिभावस्य भिन्नेषु एव प्रसिद्धिः भिन्नेषु एव प्रसिद्धेः तदा एकस्मिन् विरोधात् कथम एकस्यैव शब्दस्य कृते संज्ञात्व व्यवहारः संगित्तञ्च व्यवहारः। यत्र बोध्यता भवति, यः बोध्य विषयः भवति सः संगी, यः बोधकः भवति सः सा संज्ञा। एवं सत् बोध्य बोधकयोर्भेदादपि संज्ञासंगिनोर्मध्ये भेदः।
स्वमरूपम इति शास्त्रेण एतेन किम आगच्छति यद कथम भवितुम शक्नोति यद शब्दः बोध्यः अपि शब्दः बोधकः अपि सह एव शब्दः बोध्यः सह एव शब्दः बोधकः उभयोः विरोधात् कथम संज्ञा संगी भावः भवितुम शक्नोति। स्वमरूपम इति शास्त्रेण बोध्यमानम् एकस्मिन्नेव शब्दे बोधक स्वरूपत्वेन संज्ञात्वं बोध्य स्वरूपत्वेन च संगित्वमिति नोपपद्यते यद्यपि नोपपद्यते। अतः विरोधः अमुम विरोधम निराकर्तुमेव इदं पद्यम आचार्यः लिखितवान् भेदेन अवगृहीतौ द्वौ शब्दधर्मौ अपोद्धृतौ इति। तो यद्यपि एकस्मिन् एकाधिकरणे शब्दरूपे संगित्वं संज्ञात्वं च न भवितुमर्हति तथापि लक्ष्य लक्षण घटकत्वेन अभिन्नेपि शब्दे लक्ष्य घटकः शब्दः लक्षण घटकः शब्दः यद्यपि अभिन्नः तथापि उपाधिकृतं भेदम उपादाय उपाधिकृतं भेदम आदाय संज्ञा संगी व्यवहारः कर्तव्यः। यथा अग्नेर्ढक् इत्यस्मिन् सूत्रे यह अग्निशब्दः सः लक्षण घटकः आग्नेयम् इत्यत्र यह अग्निशब्दः यह अग्नि लक्ष्यस्थः अग्निशब्दः यस्मात् शब्दात् प्रत्ययः भवति सः शब्दः सः अग्निशब्दः संगिबोधकः। यद्यपि उभयोः सूत्रस्थः यह अग्निशब्दः अथ च लक्ष्यस्थः यह अग्निशब्दः यद्यपि उभयोः शब्दयोः या उभय शब्दनिष्ठाया आनुपूर्वी तस्याः आनुपूर्व्याः अग्निशब्दत्वरूपायाः आनुपूर्व्याः ऐक्येपि समानत्वेपि समानत्वेन यद्यपि एकः एव शब्दः इति प्रतीयते यतो हि आनुपूर्वी भेदात् एव शब्दभेदः अत्र नास्ति आनुपूर्व्यां भेदः समानत्वेपि आनुपूर्व्याः समानत्वेपि उपाधिकृतं भेदमादाय उभयोः मध्ये भेदव्यवहारः कल्पनीयः भेदव्यवहारः कर्तव्यः। लक्ष्यस्थरूपा उपाधिः अथ च लक्षणस्थरूपा उपाधिः इति उपाधिकृतं भेदमादाय उभयोः शब्दयोः भेदः कर्तव्यः। अयञ्च उपाधिकृतः भेदः न हि मात्र शास्त्रे एव एकस्मिन् वस्तुनि लोकेपि उपाधिकृतं भेदमादाय भेदव्यवहारः दृश्यते शास्त्रेपि एकस्मिन् शब्दे उपाधिकृतं भेदमादाय भेदव्यवहारः दृश्यते लोकव्यवहारः अपि तथा वर्तते शास्त्रेपि तथा प्रक्रिया संपादिता वर्तते। तत्र पूर्वम् एकस्मिन्नेव वस्तुनि भेदं काल्पनिकं भेदमादाय उपाधिकृतं भेदमादाय कथं भिन्नत्वं व्यवहारः इति पूर्वं दृष्टान्तम् अहम् उपस्थापयामि। कुण्डलकटकादिकं सुवर्णाद् अन्यत् वस्तु सुवर्णात् अन्यत् वस्तु न सुवर्णाद् अन्यत् किन्तु सुवर्णमेव। कुण्डलकटकादिकं सुवर्णात् अन्यद् नास्ति सुवर्णात् भिन्नत्वं न वर्तते तत्र किन्तु सुवर्णमेव। तथापि उभयोर्मध्ये भेदः
सुवर्णम प्रकृति कुंडल कटिकादिकयोः विकृतित्वं वर्तते। अतः प्रकृति विकृति भेद कृतम उभयोर्मध्ये भेदम आदाय भवति भेद संबंध व्यपदेशः सुवर्णस्य कुंडलमिति। यतो हि षष्ठी प्रतियोगी वाचकात् शब्दादेव सर्वदा भवति। षष्ठी इति सूत्रेण विधीयमाना या षष्ठी विभक्ति भवति सा सर्वदा प्रतियोगी वाचकादेव। तो सुवर्णस्य कुंडलम इत्यत्र सुवर्ण प्रतियोगिक कुंडलानुयोगिकः। प्रतियोगिता अनियोगिता च प्रतियोगिता निरूपिता नियोगिता भवति, अनियोगिता निरूपकः प्रतियोगी भवति। अतः प्रतियोग्य नियोगी भावः भेदे एव संभवति। एवं सति षष्ठी सर्वदा भेदे एव प्रतियोगी वाचकादेव। अभेदे षष्ठी न भवति इत्यत्र स्वयमेव भगवता भाष्यकारेण राहोः शिरः इत्यस्मिन् वाक्ये राहु शब्दस्य षष्ठ्याः उपपादनं षष्ठी विभक्तेः षष्ठ्याः उपपादनं कृतं भेदम् आरोप्य यदि अभेदेपि षष्ठी स्यात् तदा तत्र एतत्क्षणावच्छिन्नो राहुः एतत्क्षणावच्छिन्नं शिरः इति क्षणिकं भेदमादाय षष्ठ्याः उपपादनपरक भाष्यस्य वैयर्थ्यापत्तिः स्यात्। तद्भाष्य प्रामाण्यात् इदं तु निश्चप्रचमेव कल्प्यते यद् षष्ठी विभक्तिः भेदे एव भवति, संबंध प्रतियोगी वाचकादो भवति। सुवर्णस्य कुंडलम इत्यत्र इदं वाक्यं श्रूयते सुवर्णस्य कुंडलम। तो सुवर्णस्य कुंडलम इदं वाक्यं श्रूयते। सुवर्ण पदात् षष्ठी विभक्ति च सर्वत्र भेदे एव भवति भाष्य प्रामाण्यात्। तत्र सुवर्ण कुंडलयोर्मध्ये कः भेदः? कुंडले सुवर्णातिरिक्तत्वं किमस्ति? कटककुंडलादिषु आभूषणेषु सुवर्णातिरिक्तत्वं किमस्ति? किमपि नास्ति, एकमेव तत्त्वं। तथापि तत्र भेदव्यवहारः, तत्र भेदव्यवहारः काल्पनिकः एव। उपाधिः इयमेव वर्तते यद् सुवर्णपदं प्रकृतिपदवाच्यं। प्रकृतिः कुंडलं विकृतिः। एवं रीत्या प्रकृति विकृति भावः उभयोर्मध्ये विद्यते सुवर्णकुंडलयोर्मध्ये। अतः प्रकृति विकृति भेद कृतम् उपाधिमादाय प्रकृति विकृति भेद कृतं काल्पनिकं भेदमादाय षष्ठ्याः उपपादनं सुवर्णस्य कुंडलमिति वाक्यव्यवहारः। एवमेव व्याकरणेपि आभ्यामिति लक्ष्यं वर्तते। आभ्यामित्यत्र सुपिचैति सूत्रेण दीर्घः ञयादौ सुपपरे ञयादौ सुपिपरे अदन्ताङ्गस्य दीर्घः इत्यर्थकेन सुपिचैति सूत्रेण दीर्घः। तत्र अकारः एकः एव अदन्ताङ्गस्य दीर्घः भवति। यतः सुपिचैति सूत्रेण एकस्मिन् अकारे अदन्तत्व व्यवहारः कथम्? यतो हि अकारः अन्तः यस्य सः अदन्तः तथा भूतम् अंगम्। तत्र तु अकारः एकाकी एव। एकस्मिन्नेव अकारे समुदाय निमित्तकः भेदः कथं भविष्यति? तत्र व्यपदेशि वदेकस्मिन्
इति न्यायेन इति अनया परिभाषया तत्र एकस्मिन्नेव कारे भेदमारोप्य अदन्तत्व व्यवहारं सम्पाद्य सुपि च इत्यनेन दीर्घः भवति आभ्यामिति लक्ष्यस्य सिद्धिर्जायते साधुत्वं जायते। अतः एवमेव एकस्मिन्नच्यपि अजन्तत्व व्यवहारः बहुषु स्थलेषु कृतः वर्तते। एवं रीत्या लोकेपि एकस्मिन्नेव वस्तुनि उपाधिकृतं भेदमादाय यथा भेद व्यवहारः तथा व्याकरण शास्त्रेपि एकस्मिन्नेव शब्दे उपाधिकृतं भेदमादाय भेद व्यवहारः तथा प्रकृते स्वरूपं शब्दस्य शब्द संज्ञा इति सूत्र विषयेपि लक्षण घटकत्व लक्ष्य घटकत्व रूप उपाधिकृतं उपाधि भेदकृतं भेदमाश्रित्य उपाधि भेदकृतं भेदमाश्रित्य एकस्मिन्नेव अग्निशब्दे संज्ञा संगिभावः भेद निबंधनं कार्यञ्च कर्तुं शक्यते भवत्येव भेद निबंधनं कार्यम्। तत्र अगनेर ढक इत्यादि लक्षण घटकः एव अग्निशब्दः लक्ष्य शब्द स्वरूप बोधकः। अगनेर ढक इत्यस्मिन् सूत्रे यह अग्निशब्दः वर्तते लक्षण घटकः यह अग्निशब्दः सः लक्ष्य शब्द स्वरूप बोधकः सन् संज्ञा भवति संज्ञावाचकः। लक्ष्य घटकः यह आग्नेयम् इत्यत्र लक्ष्य घटकः यह अग्निशब्दः बोध्यः सन् संगी भवति। अतः एकः एव अग्निशब्दः या एकस्मिन्नेव अग्निशब्दे संज्ञात्व व्यवहारः संगित्वञ्च व्यवहारः मात्र उपाधिः वर्तते लक्षण घटकत्व लक्ष्य घटकत्वञ्च इति। एवं रीत्या लक्षण घटकेन अग्निशब्देन संज्ञा भूतेन बोधितात् अग्नि संगिनः अग्निशब्दात् लक्ष्य भूतात् भवति ढक प्रत्ययः आग्नेयमिति लक्ष्यस्य साधुत्वम्। एवं सति एकस्मिन्नपि शब्दे संज्ञा संगिभाव व्यवहारः उपाधिकृतं भेदमादाय कर्तुं शक्नुमः। अतः एवं न वक्तुं शक्नुमः यद भेदे एव संज्ञा संगी व्यवहारः वास्तविक भेदे एव संज्ञा संगी व्यवहारः किंतु काल्पनिक भेदेपि उपाधिकृत भेदेपि संज्ञा संगी व्यवहारः भवत्येव लोकेपि दृश्यते शास्त्रेपि दृश्यते। अतः एकस्मिन् शब्दे ग्राह्यत्वं ग्राहकत्वमिति शक्तिद्वयस्य अनुपपत्तिर्नास्ति। इदानीं प्रश्नः अयमागच्छति यत् अभिन्नस्यैव शब्दस्य स्वेन स्वस्य बोधकत्वे संकेतग्रहात् पूर्वं संज्ञाशास्त्र घटकं वृद्धिरादैच इत्यादि पदं दृष्टान्तं भवितुमर्हति। इदानीं वक्तुम् उपक्रमते आचार्यः यत् वृद्ध्यादयो यथा शब्दाः स्वस्वरूप निबन्धनाः आदैच प्रत्यायितैः शब्दैः सम्बन्धं यान्ति संगिभिः। संज्ञा संगी भावः कदा भवति सम्बन्धं यान्ति संगिभिः। इदं कारिकायाः अन्तिमं वाक्यं वर्तते सम्बन्धं यान्ति संगिभिः शब्दैः सम्बन्धं यान्ति संगिभिः। तो आदैच प्रत्यायितैः शब्दैः सम्बन्धं यान्ति संगिभिः इत्यत्र
संगिभिः संबंधम यान्ति। संज्ञा संज्ञा संगी भावः कदा यदा संकेतग्रहानन्तरम एव शब्दार्थयोः संबंध ज्ञानम। ततः पूर्वं शब्दार्थयोः मध्ये संबंधस्य विद्यमानत्वेपि अस्य शब्दस्य अयं शब्दः एतदर्थवाच्यकः इत्याकारकः यावत् संकेतग्रहं न भवति, यावत् संकेतग्रहो न भवति तावत् अस्य शब्दस्य अनेन अर्थेन सह संबंधः इति ज्ञानं न जायते। अतः संज्ञा संगिभावयोः ज्ञानं शब्दार्थयोः संबंधानन्तरमेव जायते। तदेव इदानीं वक्ति आचार्यः यत् यथा वृद्ध्यादयः संज्ञा सूत्र घटकाः, वृद्ध्यादय अर्थात वृद्धिरादय इति सूत्रम, तो वृद्ध्यादय अर्थात संज्ञा सूत्र घटकाः वृद्धि गुणादयः शब्दाः स्वस्वरूप निबंधनाः आनुपूर्विबोधकाः कदा संज्ञा संगि संबंधि ग्रहात पूर्वम, संज्ञा संगि संबंधि ग्रहात पूर्वम स्वानुपूर्वि स्वस्वरूप प्रवृत्ति निमित्तकाः वृद्ध्यादि वर्णाः आनुपूर्वि बोधकाः सन्तः अपि आदैच प्रत्यायितैः अर्थात आदैच पद बोधितैः, आदैच प्रत्यायितैः इत्यस्य अर्थः आदैच पद बोधितैः शब्दैः आदैचिति वर्णानुपूर्वरूपैः संज्ञिभिः वृद्ध्यादि शब्द बोध्यत्वेन संकेत्यमानैः संबंधं तादात्म संकेतम यान्ति। तथैव सूत्र घटकः अग्निशब्दः अग्नेर्ढक् इति सूत्र घटकः अग्निशब्दः आग्नेयमिति प्रयोग घटकस्य अग्निशब्दस्य बोधकः अग्न्यर्थवाचकेन अग्निशब्देन संज्ञा संगी भावं संबंधं याति इति तात्पर्यमस्याः। सारांशः अयं वर्तते यद् व्याकरणशास्त्रे संज्ञाशास्त्रेण संज्ञाशब्दात् क्वचित् भिन्नरूपाणां क्वचित् अभिन्नरूपाणां संज्ञिनां तादात्म्यरूपः संकेतो बोध्यते। तत्र एकम् उदाहरणं स्वीकरोतु। आदिरन्ते नीति सूत्रं वर्तते। आदिरन्तेन सहेता इदं सूत्रं किं करोति यद् यथा दीक्षितेन उक्तं यद् आदिरन्तेन सहेता इति सूत्रेण कृता संज्ञा, आदिरन्तेन सहेता इति सूत्रेण कृता संज्ञा प्रत्याहार शब्देन व्यवह्रियते इति सिद्धांत कौमुद्याः संज्ञा प्रकरणे एव लिखितं वर्तते। आदिरन्तेन सहेता इत्यनेन सूत्रेण कृता संज्ञा प्रत्याहार शब्देन व्यवह्रियते इति। तत्र आदिरन्तेन इत्यादि संज्ञाशास्त्रेण का संज्ञा भवति? अणादि संज्ञा, इणादि संज्ञा अर्थात प्रत्याहार शब्देन व्यवह्रियते इति। यथा प्रत्याहारः गृह्यते इक प्रत्याहारः इञ् प्रत्याहारः, तत्र संज्ञा बोधकं पदं प्राप्तम् आगतम् इण् पदम् अथवा इञ् पदं वा, किंतु संज्ञा बोधकात् पदात् भिन्न रूपमेव वर्तते संज्ञि बोधकं पदं। यतो हि प्रत्येकस्य वर्णस्य
या प्रत्येकस्य वर्णस्य तत् संज्ञात्व व्यवहारः भवति। एकं वाक्यं वर्तते यद् आद्यन्ताभ्याम् अवयवाभ्याम् अवयवी समुदायः आक्षिप्यते तस्य च लक्ष्य युगपद प्रयोगाभावात् अवयवेषु अवतरन्ति संज्ञा मध्यगेषु विश्राम्यति न तु आद्यन्तयोः संज्ञा स्वरूपान्तरभावेन तयोः पारार्थ निर्णयात् इति मनोरमायाम् उक्तम्। तात्पर्यमिदमेव वर्तते यत् आद्यन्ताभ्याम् अवयवाभ्याम् अवयवी समुदायः आक्षिप्यते तस्य च युगपद लक्ष्य प्रयोगाभावात् अवयवेषु अवतरन्ति संज्ञा मध्यगेषु विश्राम्यति। तात्पर्यमिदमेव यत् प्रत्येक वर्णानां यथा इण प्रत्याहारे इकारादिणान्त समुदाय घटकाः ये वर्णाः तेषु वर्णेषु प्रत्येकोऽपि वर्णः इणपदवाच्यः इणत्वेन तस्य व्यवहारः भवति। अतः अत्र यः संकेतः वर्तते शब्दार्थयोः मध्ये इण इति शब्दः प्रत्येकः वर्णः अर्थः तयोः मध्ये संकेतः यः सः भिन्न रूपे एव अभेदत्वं तत्र नास्ति भिन्न रूपे एव संकेतः। अतः अत्र संज्ञा संगी भाव संबंधः तादात्म्येन रूपेण यः कृतः संकेतः तेन संकेतेन भिन्न रूपे एव बोध्यते। एवमेव इको यणचि इत्यादि विधि शास्त्रेषु सूत्रोच्चरितानाम् इग यण अजादि पदानाम् अस्थान्यादेश भावः स्वमरूपं शब्दस्य शब्द संज्ञा इति संज्ञा शास्त्रेण तु अभिन्न रूपेषु एव भेद कल्पनया संज्ञा संगी भाव संबंधः बोध्यते। तत्र तु भिन्न रूपे यथा आदिरन्तेन सहेता इदं सूत्रं भिन्नेषु एव संज्ञा संगी भाव संबंधः बोध्यते अस्थान्यादेश भावः यथा भिन्नेषु एव बोधितः भवति तथा स्वमरूपं शब्दस्य शब्द संज्ञा इत्यनेन सूत्रेण संज्ञा संगी भावस्य संकेतः भिन्न रूपे न भवति किंतु अभिन्न रूपेषु एव भेद कल्पनया संज्ञा संगी भाव संबंधः बोध्यते। कारणं किमस्ति यद् यथा हम गतपद्य व्याख्यान प्रसंगे उक्तवान् अस्मि यद् घट शब्दः पटात् भिन्नः घट शब्दात् पट शब्दः भिन्नः। तत्र कारणं किमस्ति घटपटयोर्मध्ये भेद प्रतिपादनस्य कारणं किम्? कारणमिदमेव यदुभयोः शब्दयोः प्रवृत्ति निमित्तः भिन्नः प्रवृत्ति निमित्तं भिन्नं घट शब्दस्य प्रवृत्ति निमित्तं घटत्वं पट शब्दस्य च प्रवृत्ति निमित्तं पटत्वम्। अतः उभयोः शब्दयोः प्रवृत्ति निमित्तयोः भिन्नत्वात् घटपट शब्दयोर्मध्ये भेदः गोत्व स्वत्वयोः प्रवृत्ति निमित्तयोः भिन्नत्वात् गवः स्वयोर्मध्ये भेदः अभेदस्य प्रतिपादकं भवति तत्तच्छब्दनिष्ठं प्रवृत्ति निमित्तम्। भेदस्य प्रतिपादकं प्रकृति भेदः नास्ति यतोहि अगनेर ढक् इत्यस्मिन् सूत्रे यः अग्निशब्दः विद्यते अग्निरिति शब्दः विद्यते लक्ष्यस्थः यः अग्निः शब्दः उभयोः शब्दयोः एकमेव प्रवृत्ति निमित्तं उभयोः शब्दयोः एका एव आनुपूर्वी
सा च अनुपूर्वी वर्तते अग्निशब्दत्व। तो अग्निशब्दत्व रूपा सक्ततावच्छेदकता, अग्नि शब्दत्व रूपा या सक्ततावच्छेदकता सूत्र घटके अग्नि शब्दे विद्यते, सा एव सक्ततावच्छेदकता अग्निशब्दत्व रूपा सक्ततावच्छेदकता लक्ष्यस्थ अग्नि शब्देपि विद्यते। यद्यपि एकः सिद्धान्तः वर्तते यद आनुपूर्व्याः समानत्वेपि उच्चारण भेदात् भेदः भवति। आनुपूर्व्याः समानेपि उच्चारण भेदात् शब्द भेदः भवति। अत्र सः सिद्धान्तः नाश्रीयते, किन्तु प्रवृत्त निमित्त कृतः यः भेदः तं भेदमादाय एव भेदत्व व्यवहारः कर्तव्यः। स च भेदः वस्तुतः नास्ति द्वयोः सूत्रस्थ लक्ष्यस्थ अग्निशब्दयोर्मध्ये। समानान् उभयोः एका एव समाना एवान् पूर्व्याः विद्यमानत्वात्। अतः कथम इदं वक्तुं शक्नुमः यद् अयमग्निशब्दः संज्ञाबोधकः, अयमग्निशब्दः संज्ञिबोधकः इति। किन्तु अत्र भेदः कल्पनीयः। भेदः अयमेव वर्तते यद् विधिसूत्र घटकत्व प्रयोग घटकत्व इति स्थल भेदः अपि वर्तते। अर्थात तद् देश भेदादपि भेदः, काल भेदात् भेदः, देश भेदात् भेदः, उपाधि भेदात् भेदः। सूत्र देशावच्छेदेन उच्चरितः अग्निशब्दः लक्ष्य देशावच्छेदेन उच्चरितः अग्निशब्दः। तो विधिसूत्र घटकत्व प्रयोग घटकत्व रूप यह स्थल भेदः, तेन स्थल भेदेन तत्तद्देशावच्छेद भेदेन, तत्तद्देशावच्छेदस्य भेदेन तत्र भेद कल्पनया भेदमाश्रित्य उभयोर्मध्ये संज्ञा संज्ञा एकस्मिन्नेव समानान् पूर्विकत्वेपि शब्दे संज्ञा संज्ञी भाव व्यवहारः कर्तव्यः। एवं रीत्या विधि सूत्रोच्चरितः अग्निशब्दः न ढगादि कार्य भाग भवति। सूत्रे उच्चरितः यः अग्निशब्दः सः न ढगादि कार्यं लभते, किन्तु स तु केवलं स्वरूप बोधकः प्रयोग घटकस्य प्रत्यायकः एव। तेन प्रत्यायितः प्रयोग घटकः अर्थपरकः अग्निशब्दः भवति कार्यभाग, अर्थात ढगादि प्रत्ययम ढगादि कार्यम लभते। अथवा इदमपि वक्तुं शक्नुमः निष्कर्ष रूपेण यद् वृद्धिरादैच इत्यादि संज्ञा सूत्रेषु उच्चरितः यः वृद्धि शब्दः वृद्ध्यादि शब्दः सह आदैचादि शब्दयोः या वृद्धिरादैच इत्यादि संज्ञा सूत्रेषु उच्चरितयोः वृद्ध्यादैच शब्दयोः न संज्ञा संज्ञी भावः बोध्यते। वृद्धिरादैच इत्यस्मिन् सूत्रे उच्चरितः यः वृद्धि शब्दः यः आदैच शब्दः उभयोः शब्दयोः मध्ये संज्ञा संज्ञी भावः नास्ति। प्रत्युत वृद्धि शब्देन बोधितः प्रत्यायितः, वृद्धि शब्देन बोधितः प्रत्यायितः यह वृद्धि शब्दः वृद्धिरेच इति सूत्रे
तस्य शब्दस्य आदैच शब्देन सह संज्ञा संगी भावः। यतो हि कारणं संज्ञाशास्त्रेण संकेतग्रहे कृते संज्ञाशास्त्रादन्यत्र विधि प्रदेशेषु एव वृद्धादयः संज्ञाशब्दाः संज्ञिनं बोधयन्ति। वृद्धिरादैचिति सूत्रे यदि वृद्धिपदं संज्ञाबोधकं स्यात् तत्र किं कार्यं करोति? कार्यं तु वृद्धिमुद्दिश्य तु कार्यं वृद्धिरेच इति सूत्रेण भवति। सिच वृद्धि परस्मै पदेषु इति सूत्रेण भवति। मृजेर वृद्धिरिति सूत्रेण भवति। वृद्धिरादैच इति सूत्रे तो न किमपि कार्यं भवति। अतः वृद्धिरादैच इत्यस्मिन् सूत्रे संकेतग्रहात् पूर्वं यद्वृद्धिपदं यच्च आदैच पदं तच्च मात्र स्वरूपबोधकमेव। किन्तु संकेतग्रहानन्तरं वृद्धिरेचिति सूत्रे यद्वृद्धिपदं तत्तु आदैच इत्यर्थस्य बोधकं पदं विद्यते। वृद्धिरेचिति सूत्रे वृद्धिपदमिति। एवं संज्ञाशास्त्रेषु वृद्ध्यादयः शब्दाः पूर्वं स्वरूपं बोधयन्ति। ततो तद्वृद्धिशब्दप्रत्ययितेन वृद्धिशब्देन आदैच प्रत्ययितानाम् आदैचः वृद्धिपद अभिन्नाः इत्येवं तादात्म्यरूपं संकेतं बोधयन्ति। तथा सति वृद्धिरादैच इत्यादौ यत्रापि भिन्नरूपाणां संज्ञा संगिभाव संबंधः बोध्यते तत्रापि यत् वृद्धिरादैच इत्यादौ संज्ञा संगिभाव संबंधः भिन्नरूपाणां बोध्यते तत्रापि पूर्वं वृद्ध्यादि शब्दानां ग्राह्यत्वं ग्राहकत्वमिति शक्ति भेद कल्पितं भेदम उरीकृत्य स्वीकृत्य अभिन्नेपि स्वरूपमिति शास्त्रेण संज्ञा संगिभावः बोध्यते। तदनन्तरमेव तैः शब्दैः प्रत्यायितानां वृद्ध्यादीनामादैचाञ्च भिन्नरूपाणां संकेतः बोध्यते। अतः संज्ञासूत्रेष्वपि यत्र संज्ञा संगिभाव मध्ये भेदः कृतः वर्तते तेषु सूत्रेषु अपि पूर्वं शब्दः आन् पूर्व्याः बोधकः एव भवति। तदनन्तरमेव आन् पूर्वि बोधानन्तरमेव यदा संकेतग्रहः तदनन्तरमेव अर्थस्य बोधकः ततः पूर्वं न बोधकः भवति इति रीत्या एकस्मिन्नेव शब्दे संज्ञात्व व्यवहारः संगित्वञ्च व्यवहारः व्याकरणे भवति। अयमेव निष्कर्षः अस्य पद्यस्य आचार्यस्य च कारिकाद्वयस्य व्याख्यानं समाप्तं। संकल्पितं यद् व्याख्यानं तस्य समाप्तिः। अतः व्याख्यानम् अत्रैवद्य समापयामि। ये श्रोतारः अत्र संयुक्ताः सन्ति तेषां समेषां श्रोतॄणां हृदयेन कार्तज्ञं बिभर्मि। साधुवादान् च वितीर्य भूयो भूयः अभिनन्दनं करोमि वन्दनं च करोमि। धन्यवादाः। समेपि आचार्याः श्रोतारः नमो नमः।